षट्षष्टितमः सर्गः हनूमद्बलसन्धुक्षणम् अनेकशतसाहस्रे मिषण्णां हरिवाहिनीं जाम्बवान् समुदीक्षैवं हनूमन्तमथाब्रवीत् वीरवानरलोकस्य सर्वशास्त्रविशारदा तूष्णीमेकान्तमाश्रित्य हनूमन् किन्न जल्पसि हनूमन् हरिराजस्य सुग्रीवस्य समोह्यसि रामलक्ष्मणयोश्चापि तेजसा च बलेन च अरिष्टनेमिनः पुत्रो वैनतेयो महाबलः गरुत्मानिति विख्याता उत्तमः सर्वपक्षिणां बहुशो हि मया द्रष्टः सागरे स महाबलः भुजगानुद्धरन् पक्षी महावेगो महायशाः पक्षयोर्यद्बलं तस्य तावद्भुजबलं तव विक्रमश्चापि वेगश्च न ते तेनावहीयते बलं बुद्धिश्च तेजश्च सत्त्वं च हरिपुङ्गव विशिष्टं सर्वभूतेषु किमात्मानन्न बुध्यते आसीदप्सरसां श्रेष्ठा विख्याता पुञ्जिकस्थला अञ्जनेति परिख्याता पत्नी केसरिणो हरेः विख्याता दशलोकेषु रूपेणा प्रतिमा भुवि शापादभूत्ताता वानरी कामरूपिणी दुहिता वानरेन्द्रस्य कुञ्जरस्य महात्मनः कपित्वे चारु सर्वाङ्गी कदाचित् कामरूपिणी मानुषं विग्रहं कृत्वा रूपयौवनशालिनी विचित्रमाल्याभरणा महारक्षौमवासिनी आचरत् पर्वतस्याग्रे प्रावृडम्बुदसन्निभे तस्या वस्त्रं विशालाक्ष्याः पीतं रक्तं दशन्भुजशुभं स्थितायाः पर्वतस्याग्रे मारुतोपाहरच्छनैः स ददर्श ततस्तस्या वृत्ताभूरो सुसंहतौ स्तनौ च पीनौ च हितौ सुजातं चारुचाननं तां विशालायतश्रोणीं तनुमध्यामिषस्विनीं दृष्ट्वैव शुभसर्वाङ्गीं पवनः काममोहितः सा तां भुजाभ्यां दीर्घाभ्यां पर्युष्टजतमारुतः मन्मथावेष्टसर्वाङ्गो गतात्मा तामनिन्दितां सा तु तत्रैव सम्भ्रान्ता सुवृत्ता वाक्यमब्रवीत् एकपत्नीव्रतमिदं को नाशयितुमिच्छति अञ्जनायावच श्रुत्वा मारुतः प्रत्यभाषत न त्वां हिंसामि शुश्रोणी मा भूत्ते सुभगे भयं मारुतोऽस्मि गतो यत्त्वां परिष्वज्य यशस्विनी वीर्यवान् बुद्धिसम्पन्नः तव पुत्रो भविष्यति महासत्त्वो महातेजा महाबलपराक्रमः लङ्घने प्लवने चैव भविष्यति मया समः एवमुक्त्वा ततस्तुष्टा जननी ते महाकवे गुहायां त्वां महाबाहो भजग्ने प्लवगर्षभम् अभ्युत्थितं ततः सूर्यं बालो दृष्ट्वा महावने फलञ्चेति जिघृक्षुस्त्वा मुत्पुत्याभ्युत्कतो दिवं शतानि त्रीणि गत्वाथा योजनानां महाकपे तेजसा तस्य निर्धूतो न विषादङ्गतस्ततः तावदाप ततस्तूर्णमन्तरिक्षं महाकपे क्षिप्तमिन्द्रेण ते वज्रं क्रोधाविष्ठेन धीमता तदा शैलाग्रशिखरे वामोऽहनुरभ्यज्यत ततो हि नाम ध्येयन्ते हनुमानिति कीर्त्यते ततस्त्वान्निहतं दृष्ट्वा वायुर्गन्धवः स्वयं त्रैलोक्योऽभिषसंक्रुद्धो नवववौ वै प्रपञ्चनः सम्भ्रान्तश्च सुराः सर्वे त्रैलोक्ये क्षोभिते सति प्रसादयति संक्रुद्धं मारुतं भुवनेश्वराः प्रसादिते च पवने ब्रह्मा तुभ्यं वरं ददौ आशास्त्रबध्यतान्ताता समरे सत्यविक्रमा वज्रस्य च निपातेन वैरुजन्त्वां समीक्ष्य च सहस्रनेत्रः प्रीतात्मा ददौ ते वरमुत्तमं स्वच्छन्दश्च मारणन्ते भयादिति वै प्रभो तत्त्वं केसरिणः पुत्रः क्षेत्रजो भीमविक्रमः मारुतस्य उरसः पुत्रस्तेजसा चापि सत्तमः ईदृशस्य च ते ताता वर्णयामः कथं बलं कार्यं चालोकसामान्यं कर्तुं शक्तस्त्वमेव हि भवान् जीवा तवेस्माकमञ्जना गर्भसम्भवा त्वं हि वायुसुतो वत्स प्लवने चापि तत्समः वयमद्य गतप्राणा भवन्नास्त्रातु साम्प्रतं दाक्ष्यविक्रमसम्पन्नः पक्षिराज इवापरः त्रिविक्रमे मया ताता सशैलवनकानना त्रिसप्तकृत्वः पृथिवी परिक्रान्ता प्रदक्षिणं तथा चौषधयोऽस्माभिः सञ्चिता देवशासनात् निष्पन्नममृतं याभिः तदासीन्नो महद्बलं स इदानीमहं वृद्धः परहीनपराक्रमः साम्प्रतं कालमस्माकं भवान् सर्वगुणान्वितः तद्विजृम्भस्व विक्रान्तः प्लवतामुत्तमोह्यसि त्वद्वीर्यं द्रष्टुकामेयं सर्ववानरवाहिनी उत्तिष्ठ हर्यार्दूला लङ्घयस्व महार्णवं पराहि सर्वभूतानां हनूमन्या गतिस्तव विषण्णा हरयः सर्वे हनूमान् किमुपेक्षसे विक्रमस्व महावेगो विष्णुस्त्रीन् विक्रमानिव ततस्तु वै जाम्बवता प्रचोदितः प्रतीतवेगः पवनात्मजः कपिः प्रहर्षयंस्तां हरिवीरवाहिनीं चकाररूपं महदात्मनस्तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये
चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनूमद्बलसन्धुक्षणं नाम षट्षष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।